तन्नो देवीरविष्टयावोऽन्तु वीदयेः संयोरविष्टवन्दुनाः हरिः ओम् अदादोत्सवोर्णमासोऽप्याः अद्यास्यामः प्रातरग्निहोत्रम् उक्त्वा अन्यमाहवनीयं प्रणीय अग्निरन्वाददाति नगदश्रयोऽन्यमग्निं प्रणयति आज्यं पुरुषमीशानं पुरोदं पुरस्कृतं हृदमेकाक्षरं ब्रह्म व्यक्ताव्यक्तगुं सनातनं हरिः ओम् ॐ श्री महागणपतये नमः। ओम देवदेवोत्तमा देवता सार्वभौम अखिलांडकोटि ब्रह्मांड नायकस्य श्री महागणपतये नमो नमः। शिवागमस्तोत्रप्रिये शिवागमस्तोत्रप्रियं अवतारयाते। ओम रघुतोबलवर्णं पूर्णलक्ष्मीं प्रसन्नो मदयजम्बवीर्यं सञ्चरत्कर्णयुग्मम् अभयवरदस्तं वासुकीर्यसूत्रं पशुपतिसुमीशं चिन्तयेत् पिङ्गराजम्। ओम श्री महागणपतये नमो नमः। ओम योपां पुष्पं वेद पुष्पवान् प्रजावान् वृषवान् भवति चन्द्रमावान् पुष्पवान् प्रजावान् वृषवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति। यो वेदादो स्वरप्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरीडस्य यः परस्य महेश्वरः। ओम गणानां वा गणपतिं भवामहे कविं कवीनामुष्टोत्तमं ज्येष्ठराजं ब्रह्मणस्पदान शृण्वन् मोदिरस्यधानम्। ओम श्री महागणपतये नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि स्वप्नपुष्पाञ्जलिं समर्पयामि। ओम श्री महागणपति स्वामिने महागणपतिमूर्तये नमो नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलं मङ्गलप्रदायक श्रीमहागणपतये नमो